ओम गंगणपतये नमः। आज आप गणेश भगवान का बड़ा ही दिव्य एक दंत गणेश स्तोत्रम श्रवण करने वाले हैं। भगवान गणेश की कृपा पाने के लिए यह एक विशेष स्त्रोत माना जाता है। इस स्त्रोत को वैसे तो श्रवण करने मात्र से ही कल्याण हो जाता है, लेकिन कोई व्यक्ति नित्य प्रतिदिन इस स्त्रोत का पाठन करता है, उसके जीवन से संकट विघ्न विपत्ति समाप्त हो जाते हैं। गणेश भगवान की कृपा मिलती है, समस्त प्रकार के शत्रुओं पर विजय प्राप्त होती है, धन संपत्ति की प्राप्ति होती है, सौभाग्य की प्राप्ति होती है, काया निरोगी होती है, घर में सुख शांति छा जाती है, कलह कलेश मिट जाता है। चलिए भगवान गणेश का एक दंत गणेश स्तोत्र लगातार श्रवण करते हैं, जो कि हमने पूरे 5 बार श्रवण करने के लिए उपलब्ध कराया है। इस स्तोत्र को यदि आप बुधवार को सुनते हैं, बुधवार के दिन इस स्तोत्र का पाठ करते हैं तो गणेश भगवान आपके ऊपर अति प्रसन्न होते हैं। सुनते रहिए। एकदंत गणेश स्तोत्रम महाशुरम सुशांतम वै दृष्ट्वा विष्णुमुखासुराः भृगवादयश्च मुनय एकदन्तं समाययुः प्रणम्मतं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षयूचुः सदात्मरूपं सकलादिभूत ममायिनां सोऽहमचिन्तबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रूपमयं गणेशं ह्यभेद्यभेदादिविहीनमाद्यं हृदिप्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं हिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्तया पुस्तमजं त्रिसंस्था तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादसेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसन्तं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसाभिभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनं तपसा गणेशं ससिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः। सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदैव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः। एवं च सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकसमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरते हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूर्जलमध्यसंस्था यदाज्ञयापं प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्र तमेकदन्तं शरणं व्रजामः।
यदाज्ञया देवगणो दिविष्ठो ददाति वै कर्म फलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषैलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः शरवान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति यदाज्ञया वाति विभाति वायु यदाज्ञयाग्निर्जठरादिसंस्थः यदा या वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं पुरवन्ति तं कः हस्तबलेन स्तौति अतः प्राणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः रत्समद उवाच एवं स्तुत्वा च प्रह्लादं देवासमुनयश्च वै तूष्णीं भावं प्रपद्यैव नन्नतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा एकदन्तः स्तावैव वै जगादतान महाभाग हे वर्षीण भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुराः सर्षिगणाः किल वृद्धं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वभवते धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगं लभेत् ध्रुवं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीन् राज्यबन्धादिकं च यत पठतां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं च श्लोकांश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवे असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा हृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम् इत्येकदन्तगणेशस्तोत्रं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः एकदन्तगणेशस्तोत्रं महाशुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुराः भृगवादयश्च मुनय एकदन्तं समाययुः प्रणम्मतं प्रपूज्यादौ पुनस्तं नेमुरादरा तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षयूचुः सदात्मरूपं सकलादिभूत ममायिनां सोऽहमचिन्तबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं ह्यभेद्यभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं हिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ता
गदाधरमेकदन्तं गणेशमेकं त्रयबोधितारं शेवन्तया पुस्तमजं त्रिसंस्थामेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादसेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसन्तं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसाभिभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वपनं तपसा गणेशं ससिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदैव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरते हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जलमध्यसंस्था यदाज्ञयापं प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्र तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो दिविष्ठो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषैलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः शरवान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति यदाज्ञया वाति विभाति वायु यदाज्ञयाग्निर्जठरादिसंस्थः यदा या वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदिबोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं पुरवन्ति तं कः हस्तबलेन स्तौति अतः प्राणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः रत्समद उवाच एवं स्तुत्वा च प्रह्लादं देवासमुनयश्च वै तूष्णीं भावं प्रपद्यैव नन्नतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा एकदन्तः स्तावैव वै जगादतान महाभाग हे वर्षीण भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुराः सर्षिगणाः किल वृद्धं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वभवते धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगं लभेत् ध्रुवं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीन् राज्यबन्धादिकं च यत पठतां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं च श्लोक
श्लोकांश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवे असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम् इत्येकदन्तगणेशस्तोत्रम् सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः एकदन्तगणेशस्तोत्रम् महाशुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुराः भगवादयश्च मुनय एकदन्तं समाययुः प्रणम्मतं प्रपूज्यादौ पुनस्तं नेमुरादरा तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षयूचुः सदात्मरूपं सकलादिभूत ममायिनां सोऽहमचिन्तबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं ह्यभेद्यभेदादिविहीनमाद्यं हृदिप्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं हिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्तया पुस्तमजं त्रिसंस्था तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादसेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसन्तं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसाभिभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वपनं तपसा गणेशं ससिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदैव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकसमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरते हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जलमध्यसंस्था यदाज्ञयापं प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्र
समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो दिविष्ठो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषैलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः शरवान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति यदाज्ञया वाति विभाति वायु यदाज्ञयाग्निर्जठरादिसंस्थः यदा या वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं पुरवन्ति तं कः हस्तबलेन स्तौति अतः प्राणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः रत्समद उवाच एवं स्तुत्वा च प्रह्लादं देवासमुनयश्च वै तूष्णीं भावं प्रपद्यैव नन्नतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा एकदन्तः स्तावैव वै जगादतान् महाभाग हे वर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुराः सर्षिगणाः किल वृद्धं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगं लभेत् ध्रुवं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादि राज्यबन्धादिकं च यत पठतां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं च श्लोकांश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवे असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा हृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम् इत्येकदन्तगणेशस्तोत्रं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः एकदन्तगणेशस्तोत्रं महाशुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुराः भगवादयश्च मुनय एकदन्तं समाययुः प्रणम्मतं प्रपूज्यादौ पुनस्तं नेमुरादरा तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षयूचुः सदात्मरूपं सकलादिभूत ममायिनां सोऽहमचिन्तबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं यभेद्यभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं हिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः तदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं
शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं शेवन्तया पुस्तमजं त्रिसंस्थामेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादसेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसन्तं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसाभिभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वपनं तपसा गणेशं ससिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदैव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकसमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरते हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जलमध्यसंस्था यदाज्ञयापं प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्र तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो दिविष्ठो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषैलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति यदाज्ञया वाति विभाति वायु यदाज्ञयाग्निर्जठरादिसंस्थः यदा या वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदिबोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं पुरवन्ति तं कः हस्तबलेन स्तौति अतः प्राणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः रत्समद उवाच एवं स्तुत्वा च प्रह्लादं देवासमुनयश्च वै तूष्णीं भावं प्रपद्यैव नन्नतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा एकदन्तः स्तावैव वै जगादतान् महाभाग हे वर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुराः सर्षिगणाः किल वृद्धं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वभते धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगं लभे ध्रुवं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादि राज्यबन्धादिकं च यत पठतां शृण्वतां नृणां भवेच्च बन्धहीनता
एकविंशतिवारं च श्लोकांश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवे असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा हृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम् इत्येकदन्तगणेशस्तोत्रं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः एकदन्तगणेशस्तोत्रं महाशुरं सुशान्तं वै दृष्ट्वा विष्णुमुखासुराः भृगवादयश्च मुनय एकदन्तं समाययुः प्रणम्मतं प्रपूज्यादौ पुनस्तं नेमुरादरा तुष्टुबुर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षयूचुः सदात्मरूपं सकलादिभूत ममायिनां सोऽहमचिन्तबोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रूपमयं गणेशं ह्यभेद्यभेदादिविहीनमाद्यं हृदि प्रकाशस्य धरं स्वधिस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं हिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्तया पुस्तमजं त्रिसंस्था तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादसेनेदमेवं रचितं जगद्वै आनन्दरूपं समभावसन्तं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसाभिभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं सत्त्वात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वपनं तपसा गणेशं ससिद्धिरूपं विविधं बभूव सदैकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदिस्थं तथा सुसृष्टं जगदंसरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदैव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावा तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया
संहरते हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जलमध्यसंस्था यदाज्ञयापं प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो दिविष्ठो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणो चलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेषैलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः शरवान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति यदाज्ञया वाति विभाति वायु यदाज्ञयाग्निर्जठरादिसंस्थः यदा या वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं पुरवन्ति तं कः हस्तबलेन स्तौति अतः प्राणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः रत्समद उवाच एवं स्तुत्वा च प्रह्लादं देवासमुनयश्च वै तूष्णीं भावं प्रपद्यैव नन्यतुर्हर्षसंयुताः सतानुवाच प्रीतात्मा एकदन्तः स्तावैव वै जगादतान् महाभाग हे वर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुराः सर्षिगणाः किल वृद्धं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वभते धनधान्यकं गजास्वादिकमत्यन्तं राज्यभोगं लभे ध्रुवं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादि राज्यबन्धादिकं च यत पठतां शृण्वतां नृणां भवेच्च बन्धहीनता एकविंशतिवारं च श्लोकांश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवे असाध्यं साधयेन्मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा हृष्टा देवतर्षयः ऊचुः करपुटाः सर्वे भक्तियुक्ता गजाननम् इत्येकदन्तगणेशस्तोत्रं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः।